सद्गुरुं तं नमामि। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। पुष्पाञ्जलिं समर्पयामि। श्रीगुरुचरणकमलेभ्यो नमः। अनंत संसार समुद्रतारा नौकायिताभ्यां गुरुभक्तिताभ्यां वैराग्य साम्राज्य पूजनाभ्यां नमो नमः श्री गुरुपादुकाभ्यां कवित्ववाराशिसागराभ्यां दौर्भाग्यदावां बुधमालिकाभ्यां रविपत्रतिभ्यां नमो नमः श्री गुरुपादुकाभ्यां नताययो श्रीस्पतितां समीयो कदाचिदभ्याशोदरेन्द्रवर्या मूकाश्च वाचस्पतितां हिताभ्यां नमो नमः श्री गुरुपादुकाभ्यां नालीकनिकाशपदावृताभ्यां नानाविमोहादिनिवारिकाभ्यां नमः जनाभीष्टगतिप्रदाभ्यां नमो नमः श्री गुरुपादुकाभ्यां नृपालिमौली रजरत्नकान्ते सरिद्विराज चषकन्यकाभ्यां नृपद्वदाभ्यां नतलोकपङ्क्तेः नमो नमः श्री गुरुपादुकाभ्यां पापान्धकारार्कपरम्पराभ्यां तापत्रयाहीन्द्रखगेश्वराभ्यां जाड्यातिशंशोषणवाडवाभ्यां नमो नमः श्री गुरुपादुकाभ्यां समाधिषट्कप्रदवैभवाभ्यां समाधिदानव्रतदीक्षिताभ्यां प्रमाधवाङ्ग्रे स्थिरभक्तिदाभ्यां नमो नमः श्री गुरुपादुकाभ्यां स्वाच्छपराणाम् अखिलेष्टताभ्यां स्वाहा सहायक्षतुरन्दराभ्यां स्वान्ताच भावप्रदपूजनाभ्यां नमो नमः श्री गुरुपादुकाभ्यां कामादिसर्पव्रजगारुडाभ्यां विवेकवैराग्यनिधिप्रदाभ्यां बोधप्रदाभ्यां धृतमोक्षताभ्यां नमो नमः श्री गुरुपादुकाभ्यां अनन्तसंसारसमुद्रधारा